स्वर्णगर्भा वरदा वागदीश्वरी ध्यानगम्या परिच्छेद्य ज्ञानदा ज्ञानविग्रह सर्ववेदान्त संवेद्य सत्यानन्द स्वरूपिणि लोपामुद्रा चिदापीठा क्लुप्ता ब्रह्माण्ड मण्डला अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणि सर्वाधारा सुप्रतिष्ठा सदा स्वरूपधारिणि अष्टमूर्ति रजाजयत्री लोकयात्रा विदायिनी ఏకాకిని భూమరూప నిర్ద్వైతాద్వైతవర్జిత అన్నదా వసుదా వృద్ధ బ్రహ్మాద్వైత స్వరూపిణి భ్రమతి బ్రాహ్మణి బ్రాహ్మీ బ్రహ్మానంద బలిప్రియ భాషారూప బృహస్సేన భావ భావవర్జిత సుఖారాజ్య శుభకరి రాజరాజేశ్వరి రాజదాయిని రాజ్యవల్లభ.